सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यां मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभ्रावृतां मयूखैर्मित्य विभावै भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धिं पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततं भयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तिमूर्तिं सकलसुरनुतां सर्वसम्पदप्रदात्रीं सा कुङ्कुम्बलेपनमालिकुचुम्बिकस्तूरिकां समन्हस्तेषां ससर्चापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। ॐ लं पृथ्वीतत्त्वात्मिकाय श्रीललितादेवी गन्धं परिकल्पयामि। हम आकाशतत्त्वात्मिकाय श्रीललितादेवी पुष्पं परिकल्पयामि। रं वायुतत्त्वात्मिकाय श्रीललितादेवी धूपं परिकल्पयामि। रं बहिनी तत्त्वात्मिकाय श्रीललितादेवी दीपं परिकल्पयामि। वं अमृततत्त्वात्मिकाय श्रीललितादेवी अमृतनैवेद्यं परिकल्पयामि। सं सर्वतत्त्वात्मिकाय श्रीललितादेवी ताम्बूलादि सर्वोपचारान् परिकल्पयामि। ततः पारायणं कुर्यात्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीहयग्रीव उवाच। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चेदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपा साढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसहायका निजारुणप्रभापूर्मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा पुरोबिन्दमणिश्रेणी कनत्कोटिर्मण्डिता अष्टमीचन्द्रविभ्राज दलिकस्थलशोभिता मुखचन्द्रकलङ्कामृगनाभिविशेषिका वदनस्मरमाङ्गल्यगृहतोरणछिल्लिका वक्त्रलक्ष्मीपरिवाहचलन्मीनाभलोचना नवचम्पकपुष्पा वनासादण्डविराजिता ताराकान्तितिरस्कारी भरानासाभरणभासुरा कदम्बमञ्जरीक्लृप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविककपोलभू नवविद्रुमबिम्बस्न्यक्कारी दशनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटी कामोद समाकर्षी दिगन्तरा निजसंलापमाधुर्ये विनिर्भत्कसितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्ये चिबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेय चिन्ताकलोलमुक्ता फलान्विता कामेशप्रेमरत्नमणि प्रतिपणस्तनी नाभ्यालबालरोमाली लताफलकुचद्वयी लक्ष्यरोमलताधार ता समुन्नये मध्यमा स्तनभारदलन्मध्ये पट्टबन्धबलित्रया अरुणारुणकौसुम्भे वस्त्रभास्वत्कटितटी रत्नकिङ्किणीकारम्य रसनादां भूषिता कामेशज्ञातसौभाग्यमार्दगौरोदयान्विता माणिकमुक्ताकारजानुद्वये विराजिता इन्द्रगुरुगोपपरिक्षिप्तस्मरतूणा भजङ्गिका घोरगुल्फाघोरपृष्टिजयिष्णु प्रपदान्विता नखदीधितिश्छन्नमज्जन्तमोगुणा पदद्वयप्रभाजालपराकृतसरोरुहा सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मरालीमन्दगमना महालावण्यसेवधी सर्वारुणानवध्याङ्गी सर्वाभरणभूषिता शिवकामेश्वरङ्कस्था शिवास्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिग्रन्थस्था पञ्चब्रह्मसनस्थिता महापद्माटवीसंस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घास्तस्तूयमानात्मवैभवा भण्डासुरवधदिक्शक्तिसेना समन्विता सम्पत्करिस्मारूढ सिन्धूरव्रजसेविता अश्वारूढाधिष्ठितास्वकोटिकोटिविरावृता। चक्रराजतारूढ सर्वायुध परिष्कृता ये चक्रथारूढ मन्त्रिणी परिसेविता। क्रिचक्रथारूढ दंडनाथा पुरस्कृता ज्वाला मालिनी कांक्षिप्त वाहिनी प्राकार मध्यगा। भंडसेन शक्ति विक्रम हर्षिता नित्या पराक्रमाटोप निरीक्षण समुत्सुका। भंडपुत्र बदियुक्त बाला विक्रम नंदिता मंत्रिनिम्बा विरचित विसंग तोषिता। विशुक्र प्राणहरण वाराहि वीर नंदिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा। महागणेश निर्भिन्न विघ्न यंत्र परहर्षिता भंडाश्रेन्द्र निर्मुक्त शस्त्र वर्षिणी। करांगुली नखोत्पन्न नारायण दशाकृति महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निदग्ध सभंडासुर शून्यका ब्रह्मोपेन्द्र महेंद्रादि देव संस्तुत वैभवा। हरिनेत्राग्नि संदग्ध काम संजीवनौषधि श्रीमद् वाग्भवकूटैक स्वरूप मुख पंकजा। कंठादा कटि पर्यंत मध्य कूट स्वरूपणी शक्ति कूटेक तापन्य कट्य दो भाग धारिणी। मूल मंत्रात्मिका मूल कूटत्रय कलेवरा कुलामृतिक रसिका कुल संकेत पालिनी। कुलांगना कुलांतस्था कौलिनी कुलयोगिनी अकुला समयंतस्था समयाचार तत्परा। मूलाधारिक निलया ब्रह्म ग्रंथि विवेदिनी मणिपुरांतरुदिता विष्णु ग्रंथि विवेदिनी। आज्ञा चक्रांतरलस्था रुद्र ग्रंथि विवेदिनी सहस्राम्बुजारूढ़ा सुधासाराभिवर्षिणी। तडिलता समरुचि षट्चक्रोपरि संस्थिता महाशक्ति कुंडलिनी विस्तंतु तनीयसी। भवानी भावना गम्या भवारण्य कुठारिका भद्रप्रिया भद्रमूर्ति भक्त सौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवस्या भयापहा सांभवी शारदाराध्या सर्वाणी शर्मदायिनी। शांकरी श्रीकरी साध्वी शरच्चंद्र निभानना सातोदरी शांतिमती निराधारा निरंजना। निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निरूपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपंचा निराश्रया नित्यशुद्धा नित्यबुद्धा निर्वध्या निरंतरा। निष्कारणा निष्कलंका निरुपाधिर्निरीश्वरा निरागा रागमथनी निर्मदा मद नाशनी। निश्चिंता निरहंकारा निर्मोहा मोहनाशनी निर्ममा ममता हंत्री निष्पापा पापनाशनी। निष्क्रोधा क्रोध समनी निर्लोभा लोभनाशनी निसंशया संशयग्नि निर्भवा भवनाशनी। निर्विकल्पा निर्बाधा निर्भेदा भेदनाशनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचकुरा निरपाया निरतया दुर्लभा दुर्गमा दुर्गा दुखंत्री दुख सुखप्रदा। दुष्ट दूरा दुराचार समनी दोष वर्जिता सर्वज्ञा सांद्र करुणा समानाधिक वर्जिता। सर्वशक्तिमयी सर्वमंगला सद्गति प्रदा सर्वेश्वरी सर्वमयी सर्वमंत्र स्वरूपिणी। सर्वयंत्रात्मिका सर्वतंत्र रूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मणप्रिया। महारूपा महापूज्या महापातक नाशनी महामाया महासत्वा महाशक्तिर्महारती। महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्ध महासिद्धिर महायोगी सुरेश्वरी। महातंत्रा महामंत्रा महायंत्रा महासना महायाग्रमाराध्या महाभैरव पूजिता। महेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी। चतुष्षष्टि उपचाराढ्या चतुष्षष्टि कलामयी महाचतुष्षष्टि कोटि योगिनी गण सेविता। मनोविद्या चंद्रविद्या चंद्रमंडल मध्यगा चारुरूपा चारुहासा चारुचंद्र कलाधरा। चराचर जगन्नाथा चक्रराज निकेतना पार्वती पद्मनयना पद्मराग समप्रभा। पंचप्रेता सनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञान घन रूपिणी। ध्यान ध्यात्र ध्येय रूपा धर्माधर्म विवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तेजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधान करीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा। भानुमंडल मध्यस्था भैरवी भव्यमालिनी पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपातो। आब्रह्म कीटजननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फलप्रदा। श्रुति सीमंत सिंदूरी कृतपादाब्जधूलिका सकलागम संदोषुक्ति संपुट मौक्तिका। पुरुषार्थप्रदा पूर्णा भोगनी भुवनेश्वरी अंबिका नाधिनिधना हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नाम रूप विवर्जिता ह्रींकारी ह्रीमतीर्ध्या ह्योपाधेय वर्जिता। राजराजार्जिता रागिणी रम्या राजीवलोचना रंजनी रमणी रस्या रणतकिंकणी मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नि रामा रमण लंपटा। काम्या कामकलारूपा कदम कुसुम प्रिया कल्याणी जगती कंदा करुणा रस सागरा। कलावती कलालापा कांता कादम्बरी प्रिया वरदा भामनयना वारुणी मद विह्वला। विश्वाधिका वेद वेद्या विंध्याचल निवासिनी विधात्री विदजननी विष्णु माया विलासिनी। क्षेत्र क्षेत्र स्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञ पालिनी क्षय वृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता। विजया विमला वंध्या बंदारुजन वत्सला वाग्वादिनी वामकेशी वाहिनी मंडल वासिनी। भक्तिमत कल्पलतिका पशुपाश विमोचनी संहताशीष पाषंडा सदाचार प्रवर्तिका। तापत्रयाग्नि संतप्त समाह्लादन चंद्रिका तारणी तापसाराध्या तानुमध्या तमोपहा। चितिस्तत्पद लक्ष्यार्था चिदेकर स्वरूपिणी स्वात्मानंद लवीभूत ब्रह्मध्यानंद संतति। परा रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानस हंसिका। कामेश्वर प्राणनाड़ी कृतज्ञा काम पूजिता श्रृंगासर रस संपूर्णा जया जालंधर स्थिता। ओढ़याण पीठ निलया बिंदुमंडल वासनी रहुया क्रमाराध्या रहस्तर्पण तर्पिता। सद्या प्रसादनी विश्वसाक्षिणी साक्षी वर्जिता षडंग देवता युक्ता सांगुण्य परिपूरिता। नित्यक्लिन्न निरूपमा निर्वाण सुखदायिनी नित्या षोडशी का रूपा श्रीकंठार्ध शरीरिणी। प्रभावती प्रभारूपा प्रसिद्ध्या परमेश्वरी मूल प्रतिव्यक्ता व्यक्ताव्यक्त स्वरूपिणी। व्यापनी विविधाकारा विद्या विद्या स्वरूपिणी महाकाम स्नयन कुमार कौमुदी। भक्त हद भानुमद भानु संतति शिवदूती शिवाराध्या शिवमूर्ति शिवंकरी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्ट पूजिता अप्रमेया स्वप्रकाशा मनोवाचां गोचरा। चिच्छक्तिश्चेतना रूपा जड़ शक्तिर्जडात्मिका गायत्री व्याहृति संध्याध्वज वृंद निसेविता। तत्वासन तत्वमयी पंचकोशांतर स्थिता निश्चिम महिमा नित्य यौवना मद शालिनी। मदघूर्णित रक्ताक्षी मदपाटल गंडभू चंदन द्रवदिग्धांगी चाम्पिय कुसुम प्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुंडालया कौलमार्ग तत्पर सेविता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृति शांति सतिमती कांत्रिनंदिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसनी माता मलयाचल वासनी। सुमुखी नलिनी सुभ्रू शोभना सुर नायिका कालकंठी कांतिमती क्षोभणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धिविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया आरक्तवर्णा त्रिलोचना कटवांगादिप्रहणा। वदनैकसमन्विता। पायसान्नप्रिया त्वकस्तापसुलोकभयङ्करी अमृतादि महाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामाभा वदनद्वया दष्टोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादि शक्तिव्रता स्निग्धोदनप्रिया महावीरेन्द्रवरदा राकिनिम्बा स्वरूपिणी। मणिपुराब्जनिलया वदनत्रय संयुता वज्राधिकयुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिनिम्बा स्वरूपिणी। स्वाधिष्ठानमुजगता चतुर्वक्त्र मनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादि समन्विता दद्यनासक्तहृदया काकनीरूपधारिणी। मूलाधाराब्जमुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहणा वरदादिनिसेविता। मुद्गोदनासक्तचित्ता साकिन्यम्बास्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्य शक्ति समन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी। सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधराय शुक्ल संस्था सर्वतोमुखी। सर्वोदन प्रीतिचित्ता याकिनिम्बा स्वरूपिणी स्वाहा स्वधा मंत्रमेधा श्रुति स्मृतिरुत्तमा। पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवण कीर्तना पुलोम जासिता वंदे मोचनी वरवरालका। विमर्श रूपिणी विद्या वेदादि जगत प्रसू सर्व्यादि प्रशमनी सर्वमृत्यु निवारिणी। अग्रगण्य चिंत्य रूपा कलिकल्मषनाशिनी कात्यायनी कालहंत्री कमलाक्ष निसेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्ति निधिर्नियंत्री निखिलेश्वरी मैत्र्यादि वासनालभ्या महाप्रलय साक्षिणी। पराशक्ति परानिष्ठा प्रज्ञान घन रूपिणी माध्वीपानलसा मत्ता मातृकावर्ण रूपिणी। महाकैलास निलया मृणाल मृदु दोर्लता महनीया दया मूर्तिर महासाम्राज्य शालिनी। आत्मविद्या महाविद्या श्री विद्या काम सेविता श्री षोडशाक्षरी विद्या त्रिकूटा काम कोटिका। कटाक्ष किंकरी भूत कमला कोटि सेविता शिराशिता चंद्रनिभा भालस्थेन्द्र धनुप्रभा। हृदयस्था रवि प्रख्या त्रिकोणांतर दीपिका दाक्षायणी दैत्यहंत्री दक्षयज्ञ विनाशिनी। दरांदोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुर्मूर्तिर्गुणनिधिर्गोमाता गुह्य जन्मभू। देवी सिद्धनितिष्ठा दहराकाशरूपिणी प्रतिपन्मुख्यराकान्त तिथि पूजिता। कलात्मिका कलानाथा काव्यालाप विनोदिनी चामर रमावाणी सभ्य दक्षिण सेविता। आदिशक्तिर्मेयात्मा परमा पावनाकृति अनेक कोटि ब्रह्मांड जननी दिव्य विग्रहा। क्लींकारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगद्वंद्या त्रिमूर्ति स्त्री दशेश्वरी। त्र्यक्षरी दिव्य गंधाढ्या सिंदूर तिलकांचिता उमा शैलेन्द्र तनया गौरी गंधर्व सेविता। विश्वगर्भा स्वर्ण गर्भा वरदा वागधीश्वरी ध्यान गम्य परिच्छेद्या ज्ञान दया ज्ञान विग्रहा। सर्व संवेद्या सत्यानंद स्वरूपिणी लोपा मुद्राचिता लीला के ब्रह्मांड मंडला। अदृश्य दृश्य रहिता विज्ञाते वेद वर्जिता योगिनी योगदा योग्या योगानंद युगंधरा। इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूप धारिणी। अष्टमूर्ति रजा जयत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैत वर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक स्वरूपिणी बृहति ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलिप्रिया। भाषारूप बृहसेना भावाभाव विवर्जिता सुखाराध्य शुभकरी शोभना सुलभ भागती। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजकृपा राजपीठ निवेशित निजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यदायिनी। सत्यसन्धा सागर मेखला दीक्षिता दैत्य समनी सर्वलोक वशंकरी सर्वार्थदात्री सावित्री सच्चिदानंद रूपिणी देश काल परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्य रूपिणी सर्वोपाधि विनिर्मुक्ता सदाशिव पतिव्रता संप्रदायश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुहिकाराध्या कोमलांगी गुरुप्रिया स्वतंत्र सर्वतंत्रेशी दक्षिणामूर्ति रूपिणी सनकादि समाराध्या शिवज्ञान प्रदायिनी चित्तकलानंद कलिका प्रेम रूपा प्रियंकरी नाम परायण प्रीता नंदी विद्या नटेश्वरी मिथ्या जगदाधिष्ठाना मुक्तिदा मुक्ति रूपिणी लास प्रिय लयकरी लज्जारंभादि वंदिता बहुधा सुधा वृष्टि पापारण्य दवानला दौर्भाग्य तूल बातुला जराध्वांतर विप्रभा भाग्याब्धि चंद्रिका भक्त चित्त की घना घना रोग पर्वत दम्भोलिर मृत्यु दारु कुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चंडिका चंडमुंड सूर्य निपोदनी चराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्प निभाकृति ओजोवती धुतिधरा यज्ञरूपा प्रियव्रता दुराराध्य दुराधरसा पाटली कुसुम प्रिया महती मेरुनिलया मंदार कुसुम प्रिया वीराराध्य भ्राडूपा विरजा विश्वतोमुखी प्रत्यगरूपा पराकाशा प्राणदा प्राणरूपिणी मातंड भैरवाराध्या मंत्रिण्यस्त राज्यधू त्रिपुरेशी दस्यना निश्चय परापरा सत्य ज्ञानानंद रूपा सामरस्य परायणा कपर्दिनी कलामाला काम दुक्काम रूपिणी कलानिधि काव्यकला रसज्ञा रस सेवधि पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परंज्योति परंधाम परमाणु परात्परा पासस्ता पासंत्री परमंत्र विभेदिनी मूर्ता अमूर्ता नित्य तृप्ता मुनि मानस हंसिका सत्यव्रता सत्यरूपा सर्वंत्रयामणि सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रस्वित्री प्रचंडाज्ञा प्रतिष्ठा प्रकटाकृति प्राणेश्वरी प्राणदात्री पंचाशतपीठ रूपिणी विशृंखला वितस्था वीरमाता वियत्प्रसू मुकुंदा मुक्ति निलया मूल विग्रह रूपिणी भावज्ञा भावरोगग्नि भवचक्र प्रवर्तनी छंद सारा शास्त्र सारा मंत्र सारा तलोदरी उदार कीर्ति रुद्धाम वैभवा वर्ण रूपिणी जन्म तु जरा तप्त जन विश्रांत दायिनी सर्वोपनिषदृष्टा शांतितीता कलात्मिका गंभीरा गगनंतस्था गर्विता गान लोलुपा कल्पना रहिता काष्ठा कांता कांताद विग्रह कार्यकार निर्मुक्ता काम केली तरंगिता कनक कनक ताटंका लीला विग्रह धारिणी अजाक्षर निर्मुक्ता मुग्धाक्षि प्रसादिनी अंतर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रैत्रिवर्ग निलया तिष्ठा त्रिपुर मालिनी निरामया निरालंबा स्वात्मा रामा सुधाश्रुति संसार पंख निर्मग्न समुद्रण पंडिता यज्ञ प्रिया यज्ञ करती यजमान स्वरूपिणी धर्माधारा धनाध्यक्षा धन धान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमण कारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिर्निलया कूटस्था कुल रूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्या नाद रूपिणी विज्ञान कलना कल्या विदग्धा वैन वासना तत्वाधिका तत्वमयी तत्वमर्थ स्वरूपिणी सामगान प्रिया सौम्या सदाशिव कुटुंबिनी सभ्याप सभ्य मार्गस्था सर्वापदि निवारिणी स्वस्था स्वभाव दुराधीरा धीर समर्चिता चैतन्यार्घ समाराध्या चैतन्य कुसुम प्रिया सदोदिता सदा तुष्टा तरुणादित्य पाटला दक्षिणा दक्षिणाराध्या दरस्मीर मुखाम्बुजा कौलिनी केवला नर्घ्य कैवल्य पद दायिनी स्तोत्र प्रिय स्तुतिमती श्रुति संस्तुत वैभवा मनस्विनी मानवती महेशी मंगलाकृति विश्वमाता जगद्धात्री। विशालाक्षी विरागणी प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंचप्रेत मंचाधीसायिनी। पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतैश्वर्या सर्वदा शंभु मोहिनी। धरा धरा सुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता बंदूक कुसुम प्रख्या बाला लीला विनोदनी सुमंगलेश्वरी सुवेशाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता आशोभना शुद्ध मानसा बिंदुतर्पण संतुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्री वसंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानगेय स्वरूपिणी। योनिमुद्रा त्रिखंडेशी त्रिकुणाम्बा त्रिकोणगा अनगाद्भुत चारित्रा वांछितार्दय प्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीत रूपणी अव्याज करुणामूर्ति ज्ञानध्वांत दीपिका। आबाल गोपविदिता सर्वानुलंघय शासना श्री चक्रराजनिलया श्रीमती सुंदरी। श्री शिवा शिव शक्ति स्वरूपिणी ललितांबिका एवं श्री ललिता देव्या नाम नाम सहस्रकम जगो। श्री ब्रह्मांड पुराणे उत्तरखंडे श्री हयग्रीवाग संवादे श्री ललिता सहस्रनाम स्तोत्रम कथनम द्वितीयोध्याय। श्री तत्सत ओम श्री मातृ नमः, जगदम्बिकायै नमः, ललिता देवी अर्पणमस्तु।